स्वस्ति नस्तारक्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु ओम प्रकदस्व प्रश्निमातरः सूर्यचक्षुषो विश्वेनो देव अवसागमन्नः ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाभिरसः यत्रास्तरैरङ्गै अतुष्टभागं शस्नुभिर्विषेमहि देवहितं यदायो सतमिन्न शरदो अन्त्यदेव यत्र चक्राजरदं धनुनम्मः पुत्रासो यत पितरो भवन्ति मानो मध्यारि रिखतायुरगन्तौ अदितिर्गौ अदितिरन्तरिक्षे अदितिर्माता स पिता स पुत्रा अदितिर्पञ्चजनः अदितिर्जातं महामतिरिक्त्वम् ॐ द्वौ शान्ति अन्तरिक्षे शान्ति पृथिवी शान्तिरापः शान्तिरोगदय शान्ति वनस्पतय शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वभूम शान्ति शान्तरेव शान्ति सामा शान्तिरेधि यतो यतः समीयसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो अभ्यन्न पशुभ्यः ॐ विश्वानदेव सवितरिदुरितानि पराशुभ यद्भद्रं तन्नाशुभ ॐ शान्ति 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 सर्वारिष्टान् सुशान्तिर्भवतु। बाएं हाथ में पुष्प चावल लेकर के नभे के साथ छोड़ना। थोड़ी थोड़ी चावल छोड़ना नभे के साथ। ओम श्रीमन्महागणाधिपतये नमः लक्ष्मीनाराभ्यां नमः उमा महेश्वराभ्यां नमः वाणीर्गर्भ्याभ्यां नमः सचीवृंद्राभ्यां नमः मातपितृचरणकमलेभ्यो नमः कुलदेवताभ्यो नमः स्थानदेवताभ्यो नमः ग्रामदेवताभ्यो नमः इष्टदेवताभ्यो नमः सर्वेभ्यो देवताभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः सर्वेभ्यो तीर्थेभ्यो नमः एतत् प्रधानकरं सां सदा शिवाय नमः सिद्धि बुद्धि सहिता श्रीमन्महागणाधिपतये नमः। हाथ जोड़ लेंगे। ओम सुमुखश्चे कदन्तश्च कपिलो गजकणकः लम्बोदरस्य विघटो विघ्ननाशो विनायकः धूम्रकेतो गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यपठेञ्च यादपि पूजारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नतस्य न जायते शुक्लां वरदं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये अभिषिक्तात् सिद्ध्यर्थं पूजितो ये सुरासुरैः सर्वविघ्नहर तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते सर्वदा सर्वकार्येषु नास्ति मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनो हरिः तदेव लग्नं स्वदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते दुर्गं स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय येषामिन्दे वर्ष्यामो हृदयस्थो जनार्दन यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धर तत्र श्रीहरियो ब्रूते ध्रुवानीतरिमद्रुमः अनन्या चिन्तयन्तो मा ये जना परिभासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् ईश्वरे सकलकल्याणं भाजनं यत्र जायते पुरुषं तवयं नित्यं व्रजामि शरणमरं सर्वेश्वरं कार्येषु ते स्त्रीभुवनेश्वरा देवादिसन्तु न सिद्ध्यं ब्रह्मो जनार्दन विश्वेशं वादं दण्डिं दण्डपाणं च भैरवं वन्दे काशी गुहागङ्गा भवानी मर्कणकां वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा ओम भूर्भुवस्सुः गणेशकाभ्यताय गौरीशताय गणनाथ नमो नमस्ते। ओम भूर्भुवस्सुः गणेशकाभ्यां नमः। प्रार्थना पूर्वकं नमस्कारं समर्पयामि। बोलो गणेश भगवान की।
शिवाय नमयन्तु तवाः धूपदयाश्च प्रपदायाश्च खटपदाः विच्छन्दाय सछन्दाः सूचीभिः समयन्तु तवाः सहस्तोमाः सहस्रछन्दस आवृतः सह प्रमाहारिकय सप्तदेव्याः पूर्वेकं बन्ध मनरस्य धीरा अनवाले विरे रथयोर्नमीसन्नः यजागतो दूरमुदैति देवं तदसुपतस्य तथैवैति दूरगमं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु अयेन कर्मण्यं पशुपनीकिणो यगे क्रमन्ति विदते कुलीराः यत्पूर्वं यज्ञमन्तः प्रजनं मातनमे मनः शिवसङ्कल्पमस्तु यत् प्रजानमुतचेतो हृतिश्चयति ज्योतिरन्तर्गतं प्रजासु यस्मान्नन्विते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येन भूतं भुवनं भविष्यति परिगृहीतममृतेन सर्वं मा येन जयसितायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु अस्मिन् ऋचसामाय जुगुंसि अस्मिन् प्रतिष्ठा रतनाभाविराः यस्मिंश्चित्तं गुं सर्वं मोदं प्रजनं तन्मे मनः शिवसङ्कल्पमस्तु सुसर्तिरसमानिवयनमनिष्यान्ने नीयते अभिसुभिरवाजन्येव यत् प्रतिष्ठन् यदचिरं जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु सर्वतिष्ठद्दशाङ्गुलं उर्कुवैवीदगुं सर्वं यदभूतं यच्च भाव्यमुतामृता ततु शेषानो यदन्नेनातिरोहति एतावान् समयमादो जायासि पूरुगः पादो अस्य विश्वाभूतानि कृपादस्यामृतं दिवि कृपादूर्वै उदैतै पुरकः पादो सेहा भवत पुनः ततो विभक्तकामत शासनानसने अभि ततो विराडजायत विराजो अधिपूरुगः सजातो अन्तरिक्षत् पश्चात् भूमिमतपुरः तस्माज्जात सर्वभूत संवृतं प्रकलज्य पशुस्ताश्चक्रे वायव्यं नारण्यं ग्रामच्चे तस्माज्जात सर्वभूतर्च सामानि जज्रे छन्दागुंसि जज्रे तस्मादस्माजायन्ते तेजो भयादत गावो वज्रे तस्माजाताजाय तं यज्ञं वर्षे प्रख्यनपुरगं जातमकृतः तेन देवा अजयन्त सद्यारिषयश्चे यतपुरगं व्यदतु कथिता व्यकल्पयनं मुखं किं यस्यासीत किं बाहु किमूरु पादा उच्येते ब्राह्मणभूषमुखमासीद बाहुराजन्यकृता पुरुतदस्य दवस्य पदभाङ्गं शूद्रो अजायत ॐ चन्द्रमा मनसो जातचक्षुः सूर्यो अजाय श्रोताद्वायस प्राणसमुखादग्निः अजायत ॐ नभ्यः आसेतन्तरिक्षगुंसिष्णौद्यौः समवर्तत पद्भ्यां भूमिरिदिशः श्रोत्रा तथा लोका अकल्पयन्नः यतमुरकेण हमिका देवाय यमनवन्तत वसन्तो शासि राज्यं ग्रीसम् इमध्वं शरध्वभिः सप्तस्यासनपरते स्त्रियः सप्तसमितः कृता देवा तत् यज्ञं तन्वान अवधन्नं पुरखं पशुम् ॐ जजेन जजमयन्ददा